गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते प्राप्ते सन्निहिते काले नहीं रक्षति डुक्रुयिकरणे नहीं रक्षति डुक्रुयिकरणे प्राप्ते सन्निहिते काले नहीं रक्षति डुक्रुयिकरणे नहीं रक्षति डुक्रुयिकरणे भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दम् नलिनीदलगत जलमतितरलं तद्वज्जीवितम् अतिशयचपलं विद्धि व्याध्यभिमानग्रस्तं लोकं शोकहतं च समस्तम् यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः पश्चाज्जीवति जर्जर देहे वार्तां कोऽपि न पृच्छति गेहे यावज्जीवो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायो देहापाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चति आशावायुः बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परमे ब्रह्मणि कोऽपि न लग्नः कोऽपि न लग्नः सुखतः क्रियते रामाभोगः पश्चाद्धन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं पापाचरणम् अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यं पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहितारीतिः अङ्गं गलितं पलितं मुण्डं
दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डम् पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे पाहि मुरारे। कुरुते गंगा सागर गमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन भजति न मुक्तिं जन्मशतेन। जटिलो मुण्डीलुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढोः उदरनिमित्तं बहुकृतवेषः। रथ्याकल्पत विरचितकण्ठः पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकः तदपि किमर्थं क्रियते शोकः। अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभिक्षा तरुतलवासः तदपि न मुञ्चति आशापाशः आशापाशः। भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दम्। तृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां यल्लभसे निजकर्मोपात्तं वित्तं तेन विनोदय चित्तम्। नारीस्तनभरनाभिदेशं दृष्ट्वा मागा मोहावेशम् एतन्मांसवसादिविकारं मनसि विचिन्तय वारं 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 वारम्। कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम्। काते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कः कुत आयातः तत्त्वं चिन्तय तदिह भ्रातः। जन यौवन गर्वं हरति निमेषात् कालः सर्वम्।
चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः भवसमचित्तः सर्वत्र त्वं वाञ्छसि अचिरात् यदि विष्णुत्वम् शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्चात्मानं सर्वत्रोत्सृज भेदाज्ञानम् प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्यजपेत समाधिविधानं कुरु अवधानं महदवधानम् भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दम् काते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णव तरणे नौका गेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तम् सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः निश्चलतत्वे जीवन्मुक्तिः भगवद्गीता किञ्चिदधीता गङ्गाजल लवकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन च चर्चा गुरुचरणाम्बुज निर्भरभक्तः संसारात् अचिरात् भवमुक्तः सेन्द्रियमानस नियमादेवं द्रक्ष्यसि निजहृदयस्थं देवम् भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दम् वयसि गते कः कामविकारः शुष्के नीरे कः कासारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः सुरमन्दिर तरुमूलनिवासः शय्याभूतलम् अजिनं वासः सर्वपरिग्रह भोगत्यागः
कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति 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 एव नन्दति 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 एव भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते प्राप्ते सन्